श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्योन्नमः षट्पञ्चशतनामस्तोत्रमु अतृभू अनसूयेयो हरिर्जैनातृकोऽनुजः दुर्वाससोऽग्रजः कृष्णोऽवधूतः कपिलाग्रजः प्रतादिमो वेदबोधो वेद वेद प्रवर्त कहा कार्तवीर यप्रिय सिद्धो निसमसारो जितेन्द्र यहा जटीमत्तो बहुधात्मा कुटीच कहा परमहंसाग्र्य चार्वाकमतभंजनः निककाचारधनो बौद्धराद्धातनाशन मधुमांसादिसंतुष्टः स्तपो वृद्धो द्विजोत्तम भस्म्चन्नस्मतृगा खट्वांगी योगपट्टभृत शक्शत्रिशक् पीतांबर विराजि दीर्घनखो वेत्रपानिर्हसन्मुखः जाम्बूनदोत्थवलयो वज्रकुण्डलमण्डितः क्षणे क्षणे रूपवेददेशभेद सभक्तवाक् कोल्लापुरीजपासक्तः काशीस्नानपरायणः महोर्यासी सह्यशायी नादब्रह्मैकविष्ठितः मृदङ्गवीनारसिकत्रिपुरान्तकसंस्मृतः ज्ञानोपदेशनिरतो दत्तात्रेयो दिगम्बरः षट्पञ्चाशतिकं नाम दत्तात्रेयस्य योगिनः श्री दत्तात्रेय नित्यपाठं वरदः कार्तवीर्यादि राजराज्यप्रदोनघा विश्वश्लाघ्यो मिताचारो दत्तात्रेयो मुनीश्वरः पराशक्तिपदाश्लिष्टो योगानन्दः सनो सदोन्मदः समस्तवैरितेजोहृत् परमामृतसागरः अनसूयागर्भरत्नं भोगमोक्षसुखप्रदं श्रीपादवल्लभक् पातु श्रीनृसिंहसरस्वती नमस्ते दत्तात्रेयदयानिधे स्मृतिं ते देहि मां रक्ष भक्तिं ते देहि मे दृढं श्रीसच्चिदानन्दसद्गुरु सायिनाथमहाराज की जय सद्गुरुमूर्ति भरद्वाजमहाराज की जय भगवान् की